मूकपञ्चशती कटाक्षशतकं 31-40 स्नेहाद्रितां विदलितोत्पलकान्तिचोरां जेतारमेव जगदीश्वरि जेतुकामहं मानोद्धतो मकरकेतुरसौधुनीते कामाक्षि तावककटाक्ष कृपानवल्लीम् श्रौतीं व्रजन्नपि सदा सरणिं मुनीनां कामाक्षि सन्ततमपि स्मृतिमार्गगामीं कौटिल्यमम्ब कथम् अस्थिरतां च दत्ते चौर्यं च पङ्कजरुचां त्वदपाङ्गपातः नित्यं श्रुतेर्परिचितौ यतमानमेव नीलोत्पले निजसमीपनिवासलोलम् प्रीत्यैव पाठयति वीक्षण देशिकेन्दरः कामाक्षि किं नु तव कालिमसम्प्रदायम् भ्रान्त्वा मुहुस्तबगितस्मितः पेन राशौ कामाक्षि वक्त्ररुचिसंचयवारिराशौ आनन्दति त्रिपुरमर्दन नेत्रलक्ष्मीः आलम्ब्य देवि तव मन्दमपाङ्गसेतुम् श्यामा तव त्रिपुरसुन्दरि लोचनश्रीः कामाक्षि कन्दलितमेदुरतारकान्तिः ज्योत्स्नावती स्मितरुचापि कथं तनोति स्पर्धामगोकुवलयैश्च तथा चकोरैः कालाञ्जनं च तव देवि निरीक्षणं च कामाक्षि साम्यसरणिं समुपैति कान्त्यां निःशेषनेत्रसुलभं जगतीषु पूर्वम् अन्यत् त्रिनेत्रसुलभं तुहिनाद्रिकन्ये धूमाङ्गुरो मकरकेतनपालकस्य कामाक्षि नेत्ररुचिनीलिमचातुरीते अत्यन्तम् अद्भुतमितं नयनत्रयस्य हर्षोदयं जनयते हरिणाङ्कमौलेः आरम्भलेशसमये तव वीक्षणस्य कामाक्षि मूकमपि वीक्षणमात्रनम्रं सर्वज्ञता सकललोकसमक्षमेव कीर्तिस्वयं वरणमाल्यवती वृणीते कालाम्बुवाह इव ते परितापहारी कामाक्षि पुष्करमदः कुरुते कटाक्षः पूर्वः परं क्षणरुचा समुपैति मैत्रीम् अन्यस्तु सन्ततरुचिं प्रकटीकरोति सूक्ष्मेऽपि दुर्गमतरेऽपि गुरुप्रसादं साहाय्यकेन विचरन् अपवर्गमार्गे संसारपङ्कनिचयेन पतत्यमुं ते कामाक्षि गाढमवलम्ब्य कटाक्षयष्टिम्।